सोमनाथं महाकालं मल्लिकार्जुनमेव च ओंकारेशं वैद्यनाथं नागनाथं त्र्यम्बकं केदारेशं विश्वनाथं रामनाथं नीलेश्वरं भीमाशङ्करनामानां द्वादशाध्याः प्रकीर्तिताः। लघुस्तोत्रं सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओंकारम् अमलेश्वरं परल्यां वैद्यनाथं डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति। सम्पूर्णस्तोत्रं सौराष्ट्रदेशे वसुधावकाशे ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृतावतारं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गे सदा वसन्तं तमर्जुनं मल्लिकापूर्वमेनं नमामि संसार समुद्रसेतुम् अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहं सुरेशं कावेरिकानमर्दयोः पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्तम् ओंकारमीशं शिवमेकमीडं मीडे। पूर्वोत्तरे पारलिकाभिधाने सदाशिवं तं गिरिजासमेतं सुरासुराराधित पादपद्मं श्रीवैद्यनाथं सततं नमामि। आमर्दसंज्ञे नगरे च रम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्भुक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथ अनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। योता डाकिनी शाकिनी कासमाजे निषेव्यमानः पिशिताशनैश्च सदैव भीमापदप्रसिद्धं तं शङ्करं भक्तहितं नमामि। श्रीताम्रपर्णी जलराशियोगे निबध्य सेतुं निशिबिल्वपत्रैः श्रीरामचन्द्रेण समर्चितं तं रामेश्वराख्यं सततं नमामि। सिंहाद्रिपार्श्वेऽपि तटे रमन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पातकजातनाशः प्रजायते त्र्यम्बकमीशमीडे। हिमाद्रिपार्श्वेऽपि तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्ष महोरगाद्यैः केदार। केदारसंज्ञं शिवमीशमीडे। एलापुरी रम्ये शिवालयेऽस्मिन् समल्ल सन्तं जगदीश त्रिजगद्वरेण्यं वन्दे महोदारतरस्वभावं सदाशिवं तं धिषणेश्वराख्यम्। एतानि लिङ्गानि सदैव मर्त्या प्रातःस्फुटन्तो अमलमानसाश्च इते पुत्रपौत्रैश्च धनैरुदारैः सत्कीर्तिराजः सुखिनो भवन्ति। ज्योतिर्मयद्वादशलिङ्गाकानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा धनुर्मनुज्योतिर्भक्त्या फलं तदालोक्य निजं भजेच्छ। इति श्रीमच्छङ्कर भगवत्पाद इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य गोविन्द भगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ श्रीद्वादश ज्योतिर्लिङ्गस्तोत्रं। सन्मङ्गलानि भवन्तु। जगत्कल्याणमस्तु।